नारदकृतं श्रीगणपतिस्तोत्रम्। नारद उवाच भो गणेशसुरश्रेष्ठ लम्बोदरपरात्पर हेरम्बमङ्गलारम्भ गजवक्त्रत्रिलोचन मुक्तिदशुभदश्रीद श्रीधरस्मरणे रत परमानन्द परम पार्वतीनन्दन स्वयं सर्वत्र पूज्य सर्वेश जगत्पूज्य महामते जगद्गुरो जगन्नाथ जगदीश नमोस्तुते यत्पूजा सर्वपुरतो यः स्तुतः सर्वयोगिभिः यः पूजितः सुरेन्द्रैश्च मुनीन्द्रैस्तं नमाम्यहम् परमाराधनेनैव कृष्णस्य परमात्मनः पुण्यकेन व्रतेनैव यं प्राप पार्वती सती तं नमामि सुरश्रेष्ठं सर्वश्रेष्ठं गरिष्ठक ज्ञानिश्रेष्ठं वरिष्ठं च तं नमामि गणेश्वरम् इत्येवमुक्त्वा देवर्षिः तत्रैवान्तर्दधे विभुः नारदः प्रययौ शीघ्रमीश्वराभ्यन्तरं मुदा इदं लम्बोदरस्तोत्रम् नारदेन कृतं पुरा पूजाकाले पठे नित्यं जयं तस्य पदे पदे संकल्पितं पठेद्यो हि वर्षमेकं सुसंयतः विशिष्टपुत्रं लभते परं कृष्णपरायणं यशस्विनं च विद्वांसं धनिनं चिरजीविनं विघ्ननाशो भवेत् तस्य महेश्वर्यं यशोमलम् इहैव च सुखं भक्त्या अन्ते याति हरेः पदम्। नारद उवाच भो गणेशसुरश्रेष्ठ लम्बोदरपरात्पर हेरम्बमङ्गलारम्भ गजवक्त्रत्रिलोचन मुक्तिदशुभदश्रीद श्रीधरस्मरणे रत परमानन्द परम पार्वतीनन्दन स्वयं सर्वत्र पूज्य सर्वेश जगत्पूज्य महामते जगद्गुरो जगन्नाथ जगदीश नमोस्तुते यत्पूजा सर्वपुरतो यः स्तुतः सर्वयोगिभिः यः पूजितः सुरेन्द्रैश्च मुनीन्द्रैस्तं नमाम्यहम् परमाराधनेनैव कृष्णस्य परमात्मनः पुण्यकेन व्रतेनैव यं प्राप पार्वती सती तं नमामि सुरश्रेष्ठं सर्वश्रेष्ठं गरिष्ठक ज्ञानिश्रेष्ठं वरिष्ठं च तं नमामि गणेश्वरम् इत्येवमुक्त्वा देवर्षिः तत्रैवान्तर्दधे विभुः नारदः प्रययौ शीघ्रमीश्वराभ्यन्तरं मुदा इदं लम्बोदरस्तोत्रम् नारदेन कृतं पुरा पूजाकाले पठे नित्यं जयं तस्य पदे पदे संकल्पितं पठेद्यो हि वर्षमेकं सुसंयतः विशिष्टपुत्रं लभते परं कृष्णपरायणं यशस्विनं च विद्वांसं धनिनं चिरजीविनं विघ्ननाशो भवेत् तस्य महेश्वर्यं यशोमलम् इहैव च सुखं भक्त्या अन्ते याति हरेः पदम्। नारद उवाच
भो गणेशसुरश्रेष्ठ लम्बोदरपरात्पर हेरम्बमङ्गलारम्भ गजवक्त्रत्रिलोचन मुक्तिदः श्रीधर स्मरणे रत परमानंद परम पार्वती नंदन स्वयं सर्वत्र पूज्य सर्वेश जगत पूज्य महामते जगद्गुरो जगन्नाथ जगदीश नमोस्तुते यत्पूजा सर्वपुरतो यः स्तुतः सर्वयोगिभिः यः पूजितः सुरेन्द्रैश्च मुनीन्द्रैस्तं नमाम्यहम् परमाराधनेनैव कृष्णस्य परमात्मनः पुण्यकेन व्रतेनैव यं प्राप पार्वती सती तं नमामि सुरश्रेष्ठं सर्वश्रेष्ठं गरिष्ठक ज्ञानिश्रेष्ठं वरिष्ठं च तं नमामि गणेश्वरम् इत्येवमुक्त्वा देवर्षिस्तत्रैवान्तर्दधे विभुः नारदः प्रययौ शीघ्रमीश्वराभ्यन्तरं मुदा इदं लम्बोदरस्तोत्रं नारदेन कृतं पुरा पूजाकाले पठे नित्यं जयं तस्य पदे पदे संकल्पितं पठेद्यो हि वर्षमेकं सुषम्यतः विशिष्टपुत्रं लभते परं कृष्णपरायणं यशस्विनं च विद्वांसं धनिनं चिरजीविनं विघ्ननाशो भवेत् तस्य महेश्वर्यं यशोमलम् इहैव च सुखं भक्त्या अन्ते याति हरेः पदम्। नारद उवाच भो गणेशसुरश्रेष्ठ लम्बोदरपरात्पर हेरम्बमङ्गलारम्भ गजवक्त्रत्रिलोचन मुक्तिदः श्रीधर स्मरणे रत परमानंद परम पार्वती नंदन स्वयं सर्वत्र पूज्य सर्वेश जगत पूज्य महामते जगद्गुरो जगन्नाथ जगदीश नमोस्तुते यत्पूजा सर्वपुरतो यः स्तुतः सर्वयोगिभिः यः पूजितः सुरेन्द्रैश्च मुनीन्द्रैस्तं नमाम्यहम् परमाराधनेनैव कृष्णस्य परमात्मनः पुण्यकेन व्रतेनैव यं प्राप पार्वती सती तं नमामि सुरश्रेष्ठं सर्वश्रेष्ठं गरिष्ठक ज्ञानिश्रेष्ठं वरिष्ठं च तं नमामि गणेश्वरम् इत्येवमुक्त्वा देवर्षिस्तत्रैवान्तर्दधे विभुः नारदः प्रययौ शीघ्रमीश्वराभ्यन्तरं मुदा इदं लम्बोदरस्तोत्रं नारदेन कृतं पुरा पूजाकाले पठे नित्यं जयं तस्य पदे पदे संकल्पितं पठेद्यो हि वर्षमेकं सुषम्यतः विशिष्टपुत्रं लभते परं कृष्णपरायणं यशस्विनं च विद्वांसं धनिनं चिरजीविनं विघ्ननाशो भवेत् तस्य महेश्वर्यं यशोमलम् इहैव च सुखं भक्त्या अन्ते याति हरेः पदम्। नारद उवाच भो गणेशसुरश्रेष्ठ लम्बोदरपरात्पर
हेरम्बमङ्गलारम्भ गजवक्त्रत्रिलोचन मुक्तिदः शुभदः श्रीधर स्मरणे रत परमानंद परम पार्वती नंदन स्वयं सर्वत्र पूज्य सर्वेश जगत पूज्य महामते जगद्गुरो जगन्नाथ जगदीश नमोस्तुते यत्पूजा सर्वपुरतो यः स्तुतः सर्वयोगिभिः यः पूजितः सुरेन्द्रैश्च मुनीन्द्रैस्तं नमाम्यहम् परमाराधनेनैव कृष्णस्य परमात्मनः पुण्यकेन व्रतेनैव यं प्राप पार्वती सती तं नमामि सुरश्रेष्ठं सर्वश्रेष्ठं गरिष्ठक ज्ञानिश्रेष्ठं वरिष्ठं च तं नमामि गणेश्वरम् इत्येवमुक्त्वा देवर्षिः तत्रैवान्तर्दधे विभुः नारदः प्रययौ शीघ्रमीश्वराभ्यन्तरं मुदा इदं लम्बोदरस्तोत्रं नारदेन कृतं पुरा पूजाकाले पठे नित्यं जयं तस्य पदे पदे संकल्पितं पठेद्यो हि वर्षमेकं सुसंयतः विशिष्टपुत्रं लभते परं कृष्णपरायणं यशस्विनं च विद्वांसं धनिनं चिरजीविनं विघ्ननाशो भवेत् तस्य महेश्वर्यं यशोमलम् इहैव च सुखं भक्त्या अन्ते याति हरेः पदम् नारद उवाच भो गणेश सुरश्रेष्ठ लम्बोदरपरात्पर हेरम्बमङ्गलारम्भ गजवक्त्रत्रिलोचन मुक्तिदः शुभदः श्रीधर स्मरणे रत परमानंद परम पार्वती नंदन स्वयं सर्वत्र पूज्य सर्वेश जगत पूज्य महामते जगद्गुरो जगन्नाथ जगदीश नमोस्तुते यत्पूजा सर्वपुरतो यः स्तुतः सर्वयोगिभिः यः पूजितः सुरेन्द्रैश्च मुनीन्द्रैस्तं नमाम्यहम् परमाराधनेनैव कृष्णस्य परमात्मनः पुण्यकेन व्रतेनैव यं प्राप पार्वती सती तं नमामि सुरश्रेष्ठं सर्वश्रेष्ठं गरिष्ठक ज्ञानिश्रेष्ठं वरिष्ठं च तं नमामि गणेश्वरम् इत्येवमुक्त्वा देवर्षिः तत्रैवान्तर्दधे विभुः नारदः प्रययौ शीघ्रमीश्वराभ्यन्तरं मुदा इदं लम्बोदरस्तोत्रं नारदेन कृतं पुरा पूजाकाले पठे नित्यं जयं तस्य पदे पदे संकल्पितं पठेद्यो हि वर्षमेकं सुसंयतः विशिष्टपुत्रं लभते परं कृष्णपरायणं यशस्विनं च विद्वांसं धनिनं चिरजीविनं विघ्ननाशो भवेत् तस्य महेश्वर्यं यशोमलम् इहैव च सुखं भक्त्या अन्ते याति हरेः पदम् नारद उवाच भो गणेश सुरश्रेष्ठ लम्बोदरपरात्पर हेरम्बमङ्गलारम्भ गजवक्त्रत्रिलोचन
मुक्तिदः सुभदः श्रीद श्रीधर स्मरणे रत परमानंद परम पार्वती नंदन स्वयं सर्वत्र पूज्य सर्वेश जगत पूज्य महामते जगद्गुरो जगन्नाथ जगदीश नमोस्तुते यत्पूजा सर्वपुरतो यः स्तुतः सर्वयोगिभिः यः पूजितः सुरेन्द्रैश्च मुनीन्द्रैस्तं नमाम्यहम् परमाराधनेनैव कृष्णस्य परमात्मनः पुण्यकेन व्रतेनैव यं प्राप पार्वती सती तं नमामि सुरश्रेष्ठं सर्वश्रेष्ठं गरिष्ठक ज्ञानिश्रेष्ठं वरिष्ठं च तं नमामि गणेश्वरम् इत्येवमुक्त्वा देवर्षिस्तत्रैवान्तर्दधे विभुः नारदः प्रययौ शीघ्रमीश्वराभ्यन्तरं मुदा इदं लम्बोदरस्तोत्रं नारदेन कृतं पुरा पूजाकाले पठे नित्यं जयं तस्य पदे पदे संकल्पितं पठेद्यो हि वर्षमेकं सुशम्यतः विशिष्टपुत्रं लभते परं कृष्णपरायणं यशस्विनं च विद्वांसं धनिनं चिरजीविनं विघ्ननाशो भवेत् तस्य महेश्वर्यं यशोमलम् इहैव च सुखं भक्त्या अन्ते याति हरेः पदम्। नारद उवाच भो गणेश सुरश्रेष्ठ लम्बोदरपरात्पर हेरम्ब मङ्गलारम्भ गजवक्त्र त्रिलोचन मुक्तिदः सुभदः श्रीद श्रीधर स्मरणे रत परमानंद परम पार्वती नंदन स्वयं सर्वत्र पूज्य सर्वेश जगत पूज्य महामते जगद्गुरो जगन्नाथ जगदीश नमोस्तुते यत्पूजा सर्वपुरतो यः स्तुतः सर्वयोगिभिः यः पूजितः सुरेन्द्रैश्च मुनीन्द्रैस्तं नमाम्यहम् परमाराधनेनैव कृष्णस्य परमात्मनः पुण्यकेन व्रतेनैव यं प्राप पार्वती सती तं नमामि सुरश्रेष्ठं सर्वश्रेष्ठं गरिष्ठक ज्ञानिश्रेष्ठं वरिष्ठं च तं नमामि गणेश्वरम् इत्येवमुक्त्वा देवर्षिस्तत्रैवान्तर्दधे विभुः नारदः प्रययौ शीघ्रमीश्वराभ्यन्तरं मुदा इदं लम्बोदरस्तोत्रं नारदेन कृतं पुरा पूजाकाले पठे नित्यं जयं तस्य पदे पदे संकल्पितं पठेद्यो हि वर्षमेकं सुशम्यतः विशिष्टपुत्रं लभते परं कृष्णपरायणं यशस्विनं च विद्वांसं धनिनं चिरजीविनं विघ्ननाशो भवेत् तस्य महेश्वर्यं यशोमलम् इहैव च सुखं भक्त्या अन्ते याति हरेः पदम्। नारद उवाच भो गणेश सुरश्रेष्ठ लम्बोदरपरात्पर हेरम्ब मङ्गलारम्भ गजवक्त्र त्रिलोचन मुक्तिदः सुभदः श्रीद श्रीधर स्मरणे रत
परमानंद परम पार्वती नंदन स्वयं सर्वत्र पूज्य सर्वेश जगत पूज्य महामते जगद्गुरो जगन्नाथ जगदीश नमोस्तुते यत्पूजा सर्वपुरतो यः स्तुतः सर्वयोगिभिः यः पूजितः सुरेन्द्रैश्च मुनीन्द्रैस्तं नमाम्यहम् परमाराधनेनैव कृष्णस्य परमात्मनः पुण्यकेन व्रतेनैव यं प्राप पार्वती सती तं नमामि सुरश्रेष्ठं सर्वश्रेष्ठं गरिष्ठक ज्ञानिश्रेष्ठं वरिष्ठं च तं नमामि गणेश्वरम् इत्येवमुक्त्वा देवर्षिः तत्रैवान्तर्दधे विभुः नारदः प्रययौ शीघ्रमीश्वराभ्यन्तरं मुदा इदं लम्बोदरस्तोत्रं नारदेन कृतं पुरा पूजाकाले पठे नित्यं जयं तस्य पदे पदे संकल्पितं पठेद्यो हि वर्षमेकं सुसंयतः विशिष्टपुत्रं लभते परं कृष्णपरायणं यशस्विनं च विद्वांसं धनिनं चिरजीविनं विघ्ननाशो भवेत् तस्य महेश्वर्यं यशोमलम् इहैव च सुखं भक्त्या अन्ते याति हरेः पदम् नारद उवाच भो गणेश सुरश्रेष्ठ लम्बोदरपरात्पर हेरम्ब मङ्गलारम्भ गजवक्त्र त्रिलोचन मुक्तिद शुभद श्रीद श्रीधर स्मरणे रत परमानंद परम पार्वती नंदन स्वयं सर्वत्र पूज्य सर्वेश जगत पूज्य महामते जगद्गुरो जगन्नाथ जगदीश नमोस्तुते यत्पूजा सर्वपुरतो यः स्तुतः सर्वयोगिभिः यः पूजितः सुरेन्द्रैश्च मुनीन्द्रैस्तं नमाम्यहम् परमाराधनेनैव कृष्णस्य परमात्मनः पुण्यकेन व्रतेनैव यं प्राप पार्वती सती तं नमामि सुरश्रेष्ठं सर्वश्रेष्ठं गरिष्ठक ज्ञानिश्रेष्ठं वरिष्ठं च तं नमामि गणेश्वरम् इत्येवमुक्त्वा देवर्षिः तत्रैवान्तर्दधे विभुः नारदः प्रययौ शीघ्रमीश्वराभ्यन्तरं मुदा इदं लम्बोदरस्तोत्रं नारदेन कृतं पुरा पूजाकाले पठे नित्यं जयं तस्य पदे पदे संकल्पितं पठेद्यो हि वर्षमेकं सुसंयतः विशिष्टपुत्रं लभते परं कृष्णपरायणं यशस्विनं च विद्वांसं धनिनं चिरजीविनं विघ्ननाशो भवेत् तस्य महेश्वर्यं यशोमलम् इहैव च सुखं भक्त्या अन्ते याति हरेः पदम् नारद उवाच भो गणेश सुरश्रेष्ठ लम्बोदरपरात्पर हेरम्ब मङ्गलारम्भ गजवक्त्र त्रिलोचन मुक्तिद शुभद श्रीद श्रीधर स्मरणे रत परमानंद परम पार्वती नंदन स्वयं
सर्वत्र पूज्य सर्वेश जगत्पूज्य महामते। जगद्गुरो जगन्नाथ जगदीश नमोस्तुते। यत्पूजा सर्वपुरतो यः स्तुतः सर्वयोगिभिः। यः पूजितः सुरेन्द्रैश्च मुनीन्द्रैस्तं नमाम्यहम्। परमाराधनेनैव कृष्णस्य परमात्मनः। पुण्यकेन व्रतेनैव यं प्राप पार्वती सती। तं नमामि सुरश्रेष्ठं सर्वश्रेष्ठं गरिष्ठक। ज्ञानिश्रेष्ठं वरिष्ठं च तं नमामि गणेश्वरम्। इत्येवमुक्त्वा देवर्षिः तत्रैवान्तर्दधे विभुः। नारदः प्रययौ शीघ्रमीश्वराभ्यन्तरं मुदा। इदं लम्बोदरस्तोत्रं नारदेन कृतं पुरा। पूजाकाले पठे नित्यं जयं तस्य पदे पदे। सङ्कल्पितं पठेद्यो हि वर्षमेकं सुसंयतः। विशिष्टपुत्रं लभते परं कृष्णपरायणं। यशस्विनं च विद्वांसं धनिनं चिरजीविनं। विघ्ननाशो भवेत् तस्य महेश्वर्यं यशोमलम्। इहैव च सुखं भक्त्या अन्ते याति हरेः पदम्। इति श्री नारद पंचरात्रे ज्ञानामृतसारे प्रथमैकरात्रे गणपतिस्तोत्रम् नाम सप्तमोऽध्यायः। श्रीगणेशार्पणमस्तु। ओम श्री गणेशाय नमः।